श्री रामचंद्रमूर्ति की जय। श्रीमद् वाल्मीकि रामायणं बालकांडं प्रथमः सर्गः। ओम तपस्वाध्याय निरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवं को नु अस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यः दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु को हितः विद्वान् कः समर्थश्च कश्च एकप्रियदर्शनः आत्मवान् को जितक्रोधः द्युतिमान् को अनसूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एतद् इच्छामि अहं श्रोतुं परं कौतूहलं हि मे महर्षे त्वं समर्थो असि ज्ञातुम् एवंविधं नरं श्रुत्वा च एतत् त्रिलोकज्ञः वाल्मीकेः नारदः वचः श्रूयतामिति च आमन्त्र्य प्रहष्टः वाक्यमब्रवीत् बहवः दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्यामि अहं बुद्ध्वा तैः युक्तः श्रूयतां नरः इक्ष्वाकुवंशप्रभवः रामो नाम जनैः श्रुतः नियतात्मा महावीर्यः धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसः महाबाहुः कम्बुग्रीवः महाहनुः महाउरस्कः महेश्वासः गूढचत्रुः अरिन्दमः आजानुबाहुः सुशिराः सुललाटः सुविक्रमः समः समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षः लक्ष्मीवान् शुभलक्षणः धर्मज्ञः सत्यवसन्दश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिः वश्यः समाधिमान् प्रजापतिसमः श्रीमान् दाता रिपुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञः धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः अधीनात्मा विचक्षणः सर्वदा अभिगतः सद्भिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव सदैव प्रियदर्शनः स च सर्वगुणोपेतः कौसल्यानन्दनवर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवानपि इव विष्णुना सदृशः वीर्ये सोमवत् प्रियदर्शनः कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः धनदेन समः त्यागे सत्ये धर्मैव अपरः तम् एवं गुणसम्पन्नं रामं सत्यपराक्रमं ज्येष्ठं ज्येष्ठगुणैः युक्तं प्रियं दशरथः सुतं प्रकृतीनां हितैः युक्तं प्रकृतिप्रियकाम्यया यौवराज्येन संयोक्तुम् ऐच्छत् प्रीत्या महीपतिः तस्य अभिषेकसंभारान् दृष्ट्वा भार्या अथ कैकेयी पूर्वं दत्तवरा देवी वरम् एनम् अयाचत विवासनं च रामस्य भरतस्य अभिषेचनं स सत्यवचनात् राजा धर्मपाशेन संयतः विवासयामास सुतं रामं दशरथः प्रियं स जगाम वनं वीरः प्रतिज्ञाम् अनुपालयन् पितुर्वचननिर्देशात् कैकेय्याः प्रियकारणात् तं व्रजन्तं प्रियो भ्राता लक्ष्मणो अनुजगामनः स्नेहात् विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरं दयितः भ्रातुः सौभ्रात्रम् अनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमाया इव निर्मिता सर्वलक्षणसम्पन्ना नारीणाम् उत्तमा वधूः सीतापि अनुगता रामं शशिनं रोहिणी यथा पौरैः अनुगतो दूरं पित्रा दशरथेन च शृङ्गवेरपुरे सूतं गङ्गाकूले विसर्जयत् गुहम् आसाद्य धर्मात्मा निषाद अधिपतिं प्रियं गुहेन सहितः रामः लक्ष्मणेन च सीतया ते वच वनेन वनं गत्वा नदीः तीर्त्वा बहूदकाः चित्रकूटम् अनुप्राप्य भरद्वाजस्य शासनात् रम्य आवसतं कृत्वा रममाणा वने त्रयः देवगन्धर्वसङ्काशः तत्र ते न्यवसन् सुखं चित्रकूटं गते रामे पुत्रशोकातुरः तदा राजा दशरथः स्वर्गं जगाम विलपन् सुतं गते तु तस्मिन् भरतः वसिष्ठप्रमुखैः द्विजैः नियुज्यमानः राज्याय नैच्छत् राज्यं महाबलः स जगाम वनं वीरः रामपादप्रसादकः गत्वा तु स महात्मानं रामं सत्यपराक्रमम् अयाचत् भ्रातरं रामं
आर्यभाव पुरस्कृतः तं त्वमेव राजा धर्मज्ञ इति रामं वचो अब्रवीत। रामो अपि परमोदारः सुमुखः सुमहायशाः न च ऐच्छत् पितुरादेशात् राज्यं रामो महाबलः। पादुके च अस्य राज्याय न्यासं दत्त्वा पुनः पुनः निवर्तयामास। ततो भरतं भरत अग्रजः स कामम् अनवाप्य एव रामपादौ उपस्पृशन् नन्दिग्रामे अकरोद् राज्यं राम आगमनकाङ्क्षया। गते तु भरते श्रीमान् सत्यसन्धः जितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्र आगमनम् एकाग्रः दण्डकान् प्रविवेशः। प्रविश्यतो महारण्यं रामो राजीवलोचनः विरादं राक्षसं हत्वा शरभङ्गं ददर्शः। सुतीक्ष्णं चापि अगस्त्यं च अगस्त्यभ्रातरं तथा अगस्त्यवचनात् चैव जग्राह ऐन्द्रं शरासनं खड्गं च परमप्रीतः तूणी च अक्षय सायकौ वसतः तस्य रामस्य वने वनचरैः सह ऋषयः अभ्यगमन् सर्वे वदाय असुररक्षसां स तेषां प्रतिशुश्राव राक्षसानां सदा तदा वने प्रतिज्ञातश्च रामेण वधः संयति रक्षसां ऋषीणाम् अग्निकल्पानां दण्डकारण्यवासिनां तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी। ततः शूर्पणखा वाक्यात् उद्युक्तान् सर्वराक्षसान् करं त्रिशिरसं चैव दूषणं चैव राक्षसं निजगान रणे रामः तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनां रक्षसां निगतानि आसन् सहस्राणि 14। ततो ज्ञातिवदं श्रुत्वा रावणः क्रोधमूर्छितः सहायं वरयामास मारीचं नाम राक्षसं वार्यमाणः सुबहुशः मारीचेन च स रावणः न विरोधो बलवता क्षमः रावण तेन ते अनादृत्य तु तद्वाक्यं रावणः कालचोदितः जगाम सह मारीचः तस्य आश्रमपदं तदा तेन माया विना दूरम् अपवाह्य नृपात्मजौ जहार भार्यां रामस्य गृध्रं हत्वा जटायुषं गृध्रं च निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिली राघवः शोकसन्तप्तः विललाप आकुल इन्द्रियः तथा तेनैव शोकेन गृध्रं दग्ध्वा जटायुषं मार्गमाणः वने सीतां राक्षसं सन्ददर्शः कबन्धं नाम रूपेण विकृतं घोरदर्शनं तं निगत्य महाबाहुः ददाह स्वर्गतश्च सः स चापि कथयामास शबरीं धर्मचारिणीं श्रमणां धर्मनिपुणाम् अभिगच्छ इति राघव सो अभ्यगच्छत् महातेजाः शबरीं शत्रुसूदनः शबर्या पूजितः सम्यक् रामो दशरथात्मजः पम्पातीरे हनुमता सङ्गतः वानरेणः हनुमद्वचनात् चैव सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वं शंसद् रामः महाबलः आदितः तद् यथावृत्तं सीतायाश्च विशेषतः सुग्रीवश्चापि तत्सर्वं श्रुत्वा रामस्य वानरः चकार सख्यं रामेण प्रीतश्चैव अग्निसाक्षिकं ततो वानरराजेन वैरानुकतं कथनं प्रति रामाय आवेदितं सर्वं प्रणयात् दुःखितेन च प्रतिज्ञातं च रामेण तदा वालिवदं प्रति वालिनश्च बलं तत्र कथयामास वानरः सुग्रीवः शङ्कितश्च आसीत् नित्यं वीर्येण राघवत् प्रत्ययार्थं तु दुन्दुभेः कायमुत्तमं दर्शयामास सुग्रीवः महापर्वतसन्निभम् उत्स्मयित्वा महाबाहुः प्रेक्ष्य च अस्ति महाबलः पाद अङ्गुष्ठेन चिट्टेव सम्पूर्णं दशयोजनं बिभेद च पुनस्ताळान् सप्त एकेन महेशुना गिरिं रसातलं चैव जनयन् प्रत्ययं ततः प्रीतमनाः तेन विश्वस्तः स महाकपिः किष्किन्धां रामसहितः जगाम च गुहां ततो अगर्जत् हरिवरः सुग्रीवः हेमपिङ्गलः तेन नादेन महता निर्जगाम हरीश्वरः
अनुमान्य तदा तारां सुग्रीवेण समागतः निजगान च तत्र एनं शरेण एकेन राघवः तथा सुग्रीववचनात् हत्वा बालिनम् आहवें सुग्रीवमेव तद्राज्ये राघवः प्रत्यपादयत् स च सर्वान् समानीय वानरान् वानरर्षभः दिशः प्रस्थापयामास दिदृक्षुः जनकात्मजान् ततो रुग्रद्रस्य वचनात् सम्पातेः हनुमान् बलि शतयोजनविस्तीर्णं पुप्लुवे लवन अर्णवं तत्र लङ्कां समासाद्य पुरीं रावणपालितां ददर्श सीतां ध्यायन्तीम् अशोकवनिकां गताम् निवेदयित्वा अभिज्ञानं प्रवृत्तिं विनिवेद्य च सम् आश्वास्य च वैदेहीं मर्दयामास तोरणं पञ्चसेनाग्रगान् हत्वा सप्तमन्त्रिसुतानपि शूरम् अक्षं च निष्पिष्य ग्रहणं सम् उपागमत् अस्त्रेण उन्मुक्तम् आत्मानं ज्ञात्वा पैतामहात् वरात् मर्शयन् राक्षसान् वीरः यन्त्रिणः तान् यदृच्छया ततो दग्ध्वा पुरीं लङ्कां ऋते सीतां च मैथिलीं रामाय प्रियमाख्यातुं पुनरायात् महाकपिः सो अभिगम्य महात्मानं कृत्वा रामं प्रदक्षिणं व्यवेदयत् अमेयात्मा दृष्टा सीता इति तत्त्वतः ततः सुग्रीवसहितः गत्वा तीरं महोदधेः समुद्रं क्षोभयामास शरैः आदित्यसन्निभैः दर्शयामास च आत्मानं समुद्रः सरितां पतिः समुद्रवचनात् चैव नलं सेतुम् अकारयत् तेन गत्वा पुरीं लङ्कां हत्वा रावणमाहवे रामः सीतामनुप्राप्य परां व्रीडामुपागमत् ताम् उवाच ततो रामः परुषं जनसंसदि अमृष्यमाणा सा सीता विवेश ज्वलनं सती ततो अग्निवचनात् सीतां ज्ञात्वा विगतकल्मषां कर्मणा तेन महता त्रैलोक्यं सचराचरं स देवर्षिगणं तुष्टं राघवस्य महात्मनः बभो रामः प्रहृष्टः पूजितः सर्वदैवतैः अभिषिच्य च लङ्कायां राक्षसेन्द्रं विभीषणं कृतकृत्यः तदा रामः विज्वरः प्रमुमोदः देवताभ्यः वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितः रामः पुष्पकेण सुहृद्व्रतः भरद्वाज आश्रमं गत्वा रामः सत्यपराक्रमः भरतस्य अन्तिके रामः हनुमन्तं व्यसर्जयत् पुनराख्यायिकां जल्पन् सुग्रीवसहितः तदा पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा नन्दिग्रामे जटां हित्वा भ्रातृभिः सहितः अनघः रामः सीतामनुप्राप्य राज्यं पुनरवाप्तवान् प्रहृष्टमुदितः लोकः तुष्टपुष्टसुधार्मिकः निरामयः हि अरोगश्च दुर्भिक्षभयवर्जितः न पुत्रमरणं केचिद् रक्ष्यन्ति पुरुषाः क्वचित् न आर्यश्च अविधवा नित्यं भविष्यन्ति पतिव्रताः न च अग्निं भयं किञ्चिन् न अप्सु मज्जन्ति जन्तवः न वा तजं भयं किञ्चित् न अपि ज्वरकृतं तथा न चापिष्टुद्भयं तत्र न तस्करभयं तथा नगराणि च राष्ट्राणि धनधान्ययुतानि च नित्यं प्रमुदिताः सर्वे यथा कृतयुगे तदा अश्वमेधशतैः इष्ट्वा तथा बहुसुवर्णकैः गवां कोटि अयुतं दत्त्वा विद्वद्भ्यः विधिपूर्वकम् असङ्ख्येयं धनं दत्त्वा ब्राह्मणेभ्यः महायशाः राजवंशाः शतगुणान् स्थापयिष्यति राघवः चातुर्वर्ण्यं च लोके अस्मिन् स्वे स्वे धर्मे नियोक्ष्यति दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्यमुपासित्वा ब्रह्मलोकं प्रयास्यति इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संहितं यपठेद् रामचरितं सर्वपापैः प्रमुच्यते एतदाख्यानमायुष्यं पठन् रामायणं नरः स पुत्रपौत्रः स गणः प्रेत्य स्वर्गे महीयते पठन् द्विजो वाग् ऋषभत्वं ईयात् स्याक्षत्रियः भूमिपतित्वं ईयात् वणिक्जनः पण्यफलत्वं ईयात् जनश्च शूद्रो अपि महत्त्वम् ईयात् इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे प्रथमसर्गः। अथ द्वितीयः सर्गः। नारदस्य तु तद्वाक्यं श्रुत्वा वाक्यविशारदः पूजयामास धर्मात्मा सह शिष्यः महामुनिं यथावत् पूजितः तेन देवर्षि नारदः तथा आपृच्छ्य एव अभ्यनुज्ञातः स जगाम विहायसं
स मुहूर्तं गते तस्मिन् देवलोकं मुनिः तदा जगाम तमसा तीरं जाह्न्व्याः तु अविदूरतः स तु तीरं समासाद्य तमसाया मुनिः तदा शिष्यं माह स्थितं पार्श्वे दृष्ट्वा तीर्थम् अकर्दमम् इदं तीर्थं भरद्वाजनिशामय रमणीयं प्रसन्न अम्बो सन्मनुष्य मनो यथा न्यस्यतां कलशः तात दीयतां वल्कलं मम इदमेव अवगाहिष्ये तमसा तीर्थम् उत्तमम् एवमुक्तः भरद्वाजः वाल्मीकेन महात्मना प्रायच्छत मुनेः तस्य वल्कलं नियतः गुरोः स शिष्यहस्ताद् आदाय वल्कलं नियत इन्द्रियः विचचारः पश्यंस्तत् सर्वतो विपुलं वनं तस्य अभ्यासेतो मिथुनं चरन्तम् अनपायिनं ददर्श भगवान् तत्र क्रौञ्जयोः चारुनिस्वनं तस्मातो मिथुनात् एकं पुमांसं पापनिश्चयः जगान वैरनिलयः निषादः तस्य पश्यतः तं शोणितपरीताङ्गं चेष्टमानं महीतले भार्यातो निगतं दृष्ट्वा रुराव करुणां गिरं वियुक्ता पतिना तेन द्विजेन सहचारिणा ताम्रशीर्षेण मत्तेन पत्रिणा सहितेन वै तथाविधं द्विजं दृष्ट्वा निषादेन निपातितं ऋषेः धर्मात्मनः तस्य कारुण्यं समपद्यत ततः करुणवेदित्वात् धर्मो अयम् इति द्विजः निशाम्य रुदतीं क्रौञ्जीम् इदं वचनम् अब्रवीत् मा निषाद प्रतिष्ठां त्वम् अगमः शाश्वतीः समाः यत्क्रौञ्चमिथुनाद् एकम् अवधीः काममोहितम् तस्य इत्थं ब्रुवतश्चिन्ता बभूव हृदि वीक्षतः शोकार्तेन अस्य शकुनेः किमिदं व्याहृतं मया चिन्तयन् स महाप्राज्ञः चकार मतिमान्मतिं शिष्यं चैव अब्रवीत् वाक्यम् इदं स मुनिपुङ्गवः पादबद्धो अक्षरसमः तन्त्रीलय समन्वितः शोकार्तस्य प्रवृत्तो मे श्लोको भवतु न अन्यथा शिष्यस्तु तस्य ब्रुवतोः मुनेः वाक्यम् अनुत्तमं प्रतिजग्राह सन्तुष्टः तस्य तुष्टो अभवत् मुनिः स अभिषेकं ततः कृत्वा तीर्थे तस्मिन् यथाविधि तमेव चिन्तयन् अर्थम् उपावर्तत वै मुनिः भरद्वाजः ततः शिष्यः विनीतः श्रुतवान् गुरोः कलशं पूर्णमाधाय पृष्ठतो अनुजगामः स प्रविश्य आश्रमपदं शिष्येन सह धर्मवित् उपविष्टः कथाश्च अन्याः चकार ध्यानमास्थितः आजगाम ततो ब्रह्मा लोककर्ता स्वयं प्रभुः चतुर्मुखः महातेजा द्रष्टुं तं मुनिपुङ्गवं वाल्मीकिः अथ तं दृष्ट्वा सहसा उत्थाय वाग्यतः प्राञ्जलिः प्रणतः भूत्वा तस्थौ परमविस्मितः पूजयामास तं देवं पाद्य अर्घ्य आसनवन्दनैः प्रणम्य विधिवच्छैनं पृष्ट्वा चैव निरामयम् अथ उपविश्य भगवान् आसने परम अर्चिते वाल्मीकये च ऋषये सन्दिदेश आसनं ततः ब्रह्मणा समनुज्ञातः सोऽपि उपाविशत् आसने उपविष्टे तदा तस्मिन् साक्षात् लोकपितामहे तद्गतेन एव मनसा वाल्मीकिः ध्यानमास्थितः पापात्मना कृतं कष्टं वैरग्रहणबुद्धिना यत्तादृशं चारुरवं क्रौञ्चं हन्यादकारणात् शोचन्नैव पुनः क्रौञ्जीम् उपश्लोकम् इमं जगौ पुनः अन्तर्गतमना भूत्वा शोकपरायणः तमुवाच ततो ब्रह्मा प्रहसन् मुनिपुङ्गवं श्लोक एव अस्तु अयं बद्धः न अत्र कार्याविचारणा मत्छन्दात् एव ते ब्रह्मन् प्रवृत्ता इयं सरस्वती रामस्य चरितं कृष्णं कुरु त्वं ऋषिसत्तम धर्मात्मनः भगवतः लोके रामस्य धीमतः वृत्तं कथय धीरस्य यथा ते नारदात् श्रुतं रहस्यं च प्रकाशं च यद्वृत्तं तस्य धीमतः रामस्य सह सौमित्रे राक्षसानां च सर्वशः वैदेह्याश्चैव यद्वृत्तं प्रकाशं यदिवारहः तच्चापि अविदितं सर्वं विदितं ते भविष्यति न ते वाग् अनृता काव्ये काचित् अत्र भविष्यति कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमां यावत् स्थास्यन्ति गिरयः सरितश्च महीतले
तावद् रामायणकथा लोकेषु प्रचरिष्यति यावद् रामस्य च कथा त्वत्कृता प्रचरिष्यति तावद् ऊर्ध्वमदश्च त्वं मल्लोकेषु निवत्स्यसि इत्युक्त्वा भगवान् ब्रह्मा तत्रैव अन्तरदीयत। ततः स शिष्यः भगवान् मुनिः विस्मयम् आययौ। तस्य शिष्याः ततः सर्वे जगुः श्लोकमिमं पुनः मुहुर्मुहुः प्रीयमाणाः प्राहुश्च भृशविस्मिताः। समाक्षरैः चतुर्भिः यः पादैः गीतः महर्षिणा सो अनुव्याकरणात् भूयः शोकः श्लोकत्वम् आगतः। तस्य बुद्धिः इयं जाता महर्षेः भावितात्मनः कृष्णं रामायणं काव्यं ईदृशैः करवाणि अहम् उदारवृत्तार्थपदैः मनोरमैः। तदा अस्य रामस्य चकार कीर्तिमान् समाक्षरैः श्लोकशतैः यशस्विनः यशस्करं काव्यमुदार दर्शनः तद् उपगतसमाससन्धियोगं सममधुर उपनत अर्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसः च वदं निशामयध्वम्। इत्याशि श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे द्वितीयः सर्गः। सीतारामाभ्यां नमः। तृतीयः सर्गः। श्रुत्वा वस्तु समग्रं तद् धर्म अर्थसहितं हितं व्यक्तम् अन्वेषते भूयः यद्वृत्तं तस्य धीमतः अपस्पृश्य उदकं सम्यक् मुनिः स्थित्वा कृत अञ्जलिः प्राचीन अग्रेषु दर्भेषु धर्मेण अन्वेषते गतिं रामलक्ष्मणसीताभिराज्ञा दशरथेन च सभार्येण स राष्ट्रेण यत्प्राप्तं तत्र तत्त्वतः हसितं भाषितं चैव गतिः यावच्च चेष्टितं तत्सर्वं धर्मवीर्येण यतावत् सम्प्रपश्यति स्त्रीतृतीयेन च तथा यत् प्राप्तं चरता वने सत्यसन्धेन रामेण तत्सर्वं च अन्ववैक्षत ततः पश्यति धर्मात्मा तत्सर्वं योगमास्थितः पुरा यत्तत्र निर्वृत्तं पाणौ आमलकं यथा तत्सर्वं तत्त्वतः दृष्ट्वा धर्मेण स महामतिः अभिरामस्य रामस्य तत्सर्वं कर्तुमुद्यतः कामार्थगुणसंयुक्तं धर्मार्थगुणविस्तरं समुद्रम् इव रत्नाढ्यं सर्वश्रुतिमनोहरं यथा कथितं पूर्वं नारदेन महात्मना रघुवंशस्य चरितं चकार भगवान् मुनिः जन्म रामस्य सुमहद्वीर्यं सर्व अनुकूलतां लोकस्य प्रियतां शान्तिं सौम्यतां सत्यशीलतां नानाचित्राः कथाश्च अन्या विश्वामित्रसह अयने जानक्याश्च विवाहं च धनुषश्च विभेदनं राम राम विवादं च गुणान् दाशरथेः तथा अभिषेकं रामस्य कैकेय्या दुष्टभावतां विघातं च अभिषेकस्य रामस्य च विवासनं राज्ञः शोकं विलापं च परलोकस्य च आश्रयं प्रकृतीनां विषादं च प्रकृतीनां विसर्जनं निषाद अधिपसंवादं सूत उपावर्तनं तथा गङ्गायाश्चापि सन्तारं भरद्वाजस्य दर्शनं भरद्वाज अभ्यनिज्ञानात् चित्रकूटस्य दर्शनं वास्तुकर्मनिवेशं च भरत आगमनं तथा प्रसादनं च रामस्य पितुश्च सलिलक्रिया पादुका अग्रय अभिषेकं च नन्दिग्रामनिवासनं दण्डकारण्यगमनं विराधस्य वदं तथा दर्शनं शरभङ्गस्य सुतीक्ष्णेन समागमम् अनसूयासमाख्यां च अङ्गरागस्य च अर्पणं दर्शनं चापि अगस्तस्य धनुषः ग्रहणं तथा शूर्पणख्याश्च संवादं विरूपकरणं तथा वदं करत्रिशिरसः उत्थानं रावणस्य च मारीचस्य वदं चैव वैदेह्याः हरणं तथा राघवस्य विलापं च गृध्रराजनिबर्हणं कबन्धदर्शनं चैव पंपायाश्चापि दर्शनं शबरीदर्शनं चैव फलमूल अशनं तथा प्रलापं चैव पंपायां हनुमद्दर्शनं तथा ऋषयमूकस्य गमनं सुग्रीवेण समागमं प्रत्यय उत्पादनं सख्यं बलि सुग्रीव विग्रहं बालि प्रमथनं चैव सुग्रीव प्रतिपादनं ताराविलापं समयं वर्षरात्र निवसिनं कोपं राघवसिंहस्य
बलानाम् उपसङ्ग्रहं दिशि प्रस्थापनं चैव पृथिव्याश्च निवेदनम् अङ्गुलीयकदानं च वृक्षस्य बिलदर्शनं प्रायोपवेशनं चैव सम्पातेश्चापि दर्शनं पर्वत आरोहणं चैव सागरस्यापि लङ्घनं समुद्रवचनात् चैव मैनाकस्य च दर्शनं राक्षसीतर्जनं चैव छायाग्राहस्य दर्शनं सिंहिकायाश्च निधनं लङ्कामलयदर्शनं रात्रौ लङ्काप्रवेशं च एकस्यापि विचिन्तनम् आपानभूमिगमनम् अवरोधस्य दर्शनं रावणस्यापि पुष्पकस्य च दर्शनम् अशोकवनिकायानां सीतायाश्चापि दर्शनम् अभिज्ञानप्रधानं च सीतायाश्चापि भाषणं राक्षसीतर्जनं चैव त्रिजटा स्वप्नदर्शनं मणिप्रदानं सीतायाः वृक्षभङ्गं तथैव च राक्षसी विद्रवं चैव किङ्कराणां निबर्हणं ग्रहणं वायुसूनोश्च लङ्का दाह अभिगर्जनं प्लवनम् एव अथ मधूनां हरणं तथा राघव आश्वासनं चैव मणिनिर्यातनं तथा सङ्गमं च समुद्रेण नलसेतोश्च बन्धनं प्रतारं च समुद्रस्य रात्रौ लङ्का अवरोधनं विभीषणेन संसर्गवधोपायनिवेदनं कुम्भकर्णस्य निधनं मेघनादनिबर्हणं रावणस्य विनाशं च सीता अवाप्तिम् अरेहे पुरे विभीषण अभिषेकं च पुष्पकस्य च दर्शनम् अयोध्यायाश्च गमनं भरद्वाजसमागमं प्रेषणं वायुपुत्रस्य भरतेन समागमं रामाभिषेक अभ्युदयं सर्वसैन्यविसर्जनं स्वराष्ट्ररञ्जनं चैव वैदेह्याश्च विसर्जनम् अनागतं च यत्किञ्चित् रामस्य वसुधातले तच्चकार उत्तरे काव्ये वाल्मीकिः भगवान् ऋषिः इत्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे तृतीय सर्गः सीतारामाभ्यां नमः। चतुर्थः सर्गः प्राप्तराजस्य रामस्य वाल्मीकिः भगवान् ऋषिः चकारचरितं कृष्णं विचित्रपदम् अर्थवत् 24,000 श्लोकानाम् उक्तवान् ऋषिः तथा सर्गशतान् 5 काण्डानि तथा उत्तरं कृत्वा तु तन्महाप्राज्ञः स भविष्यं सः उत्तरं चिन्तयामास को नु एतत् प्रयुञ्जीयात् इति प्रभुः तस्य चिन्तयानस्य महर्षेः भावितात्मनः अग्रहीतां ततः पादौ मुनिवेशौ कुशीलवौ तु धर्मज्ञौ राजपुत्रौ यशस्विनौ भ्रातरौ स्वरसम्पन्नौ ददर्श आश्रमवासिनौ स तु मेधाविनौ दृष्ट्वा वेदेषु परिनिष्ठितौ वेद उपब्रह्मणर्थाय दौ अवग्राहयत प्रभुः काव्यं रामायणं कृष्णं सीतायाः चरितं महत् पौलस्त्यवधम् इत्येवं चकार चरितव्रतः पाठ्ये गेये च मधुरं प्रमाणैः त्रिभिः अन्वितं जातिभिः सप्तभिः युक्तं तन्त्रीलय समन्वितं रसैः शृङ्गारकरुणहास्य रौद्रभयानकैः वीरादिभिः रसैः युक्तं काव्यमेतत् अगायतां तौ तु गन्धर्वतत्त्वज्ञौ स्थानमूर्छनकोविदौ भ्रातरौ स्वरसम्पन्नौ गन्धर्वौ इव रूपिणौ रूपलक्षणसम्पन्नौ मधुरस्वरभाषिणौ बिम्बात् इव उत्थितौ बिम्बौ रामदेहात् तथा अपरौ तौ राजपुत्रौ काष्ण्येन धर्म्यम् आख्यानम् उत्तमं वाचो विधेयं तत्सर्वं कृत्वा काव्यम् अनिन्दितौ ऋषीणां च द्विजातीनां साधूनां च समागमे यथा उपदेशं तत्त्वज्ञौ जगतुः सुसमाहितौ महात्मानौ महाभागौ सर्वलक्षणलक्षितौ तौ कदाचित् समेतानां ऋषीणां भावितात्मनां
मध्ये सबं समीपस्थौ इदं काव्यम् अगायतां तत् श्रुत्वा मुनयः सर्वे बाष्पपर्याकुलक्षणाः साधु साधु इति तौ ऊचुः परं विस्मयम् आगताः ते प्रीतमनसः सर्वे मुनयः धर्मवत्सलाः प्रशंसुः प्रशस्तव्यौ गायमानौ कुशीलवौ अहो गीतस्य माधुर्यं श्लोकानां च विशेषतः चिरनिर्वृत्तम् अपि एतत् प्रत्यक्षम् इव दर्शितम् प्रविश्य तौ उभौ सुष्ठु तथा भावम् अगायतां सहितौ मधुरं रक्तं सम्पन्नं स्वरसम्पदा एवं प्रशस्यमानौ तौ तपः श्लाघ्यैः महर्षिभिः संरक्ततरम् अत्यर्थं मधुरं तौ अगायतां प्रीतः कश्चित् मुनिः ताभ्यां संस्थितः कलशं ददौ प्रसन्नो वल्कलं कश्चित् ददौ ताभ्यां महायशाः अन्यः कृष्णाजिनमदात् यज्ञसूत्रं तथा अपरः कश्चित् कमण्डलुं प्रादात् मौञ्जीम् अन्यः महामुनिः बृजीम् अन्यः तदा प्रादात् कौपीनम् अपरो मुनिः ताभ्यां ददौ तदा हृष्टः कुटारम् अपरः मुनिः काषायम् अपरः वस्त्रं चीरम् अन्यः ददौ मुनिः जटाबन्धम् अन्यस्तु काष्ठरज्जुं मुदान्वितः यज्ञभाण्डं ऋषिः कश्चित् काष्ठभारं तथा अपरः औदुम्बरीं बृजीम् अन्यः स्वस्ति केचित् तदा अवदन् आयुष्यम् अपरे प्राकुः मुदा तत्र महर्षयः ददुश्चैवं वरान् सर्वे मुनयः सत्यवादिनः आश्चर्यम् इदमाख्यानं मुनिना सम्प्रकीर्तितं परं कवीनामाधारं समाप्तं च यथाक्रमम् अभिगीतम् इदं गीतं सर्वगीतिषु कोविदौ आयुष्यं पुष्टिजननं सर्वश्रुतिमनोहरं प्रशस्यमानौ सर्वत्र कदाचित् तत्र गायकौ रत्यासु राजमार्गेषु ददर्श भरत अग्रजः स्ववेश्म च आनीय ततो भ्रातरौ स कुशीलवौ पूजयामास पूजार्हौ रामः शत्रुनिबर्हणः आसीनः काञ्चने दिव्ये स च सिंहासने प्रभुः उपोपविष्टैः सचिवैः भ्रातृभिश्च समन्वितः दृष्ट्वा तु रूपसम्पन्नौ विनीतौ भ्रातरौ उभौ उवाच लक्ष्मणं रामः शत्रुघ्नं भरतं तथा श्रूयतामेतदाख्यानम् अनयोः देववर्चसोः विचित्र अर्थपदं सम्यक् गायकौ अचोदयत् तौ चापि मधुरं रक्तं स्वचित्त आयत निस्वनं तन्त्रीलयवत् अत्यर्थं विश्रुत अर्थम् अगायतां ह्लादयत् सर्वगात्राणि मनांसि हृदयानि च श्रोत्र आश्रयसुखं गेयं तद्बभौ जनसंसदि इमौ मुनि पार्थिवलक्षण अन्वितौ कुशीलवौ चैव महातपस्विनौ ममापि तद्भूतिकरं प्रचक्षते महानुभावं चरितं निबोधत ततस्तु तौ रामवच प्रचोदिताः ततस्तु तौ रामवच प्रचोदितौ अगायतां मार्गविधानसम्पदा स चापि रामः परिषद्गतः शनैः बुभूषया आसक्तमना बभूव इत्याशे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 4th सर्गः सीतारामाभ्यां नमः। 5मः सर्गः सर्वा पूर्वम् इयं येषाम् आसीत् कृष्णावसुन्धरा प्रजापतिम् उपादाय नृपाणां जयशालिनां येषां च सगरो नाम सागरः येन कानितः षष्टिपुत्रसहस्राणि यं यान्तं पर्यवारयन् इक्ष्वाकूणाम् इदं तेषां राज्ञां वंशे महात्मनां महत् उत्पन्नम् आख्यानं रामायणम् इति श्रुतं तत् इदं वर्तयिष्यावः सर्वं निखिलम् आदितः धर्म काम अर्थसहितं श्रोतव्यम् अनसूयता। कौशलो नाम मुदितः स्वीतो जनपदो महान् निविष्टः सरयूतीरे प्रभूत धनधान्यवान् अयोध्या नाम नगरी तत्र आसीत् लोकविश्रुता मनुना मानवेन्द्रेण या पुरी निर्मिता स्वयं आयता 10 च 2 च योजनानि महापुरी श्रीमती 3 विस्तीर्णा सुविभक्ता महापता राजमार्गेण मगता सुविभक्तेन शोभिता मुक्तपुष्पावकीर्णेन जलसिक्तेन नित्यशः तां तु राजा दशरथः महाराष्ट्रविवर्धनः
पुरीम् आवासयामास दिवि देवपतिर्यथा कपाटतोरणवतीं सुविभक्ता अन्तर आपणां सर्वयन्त्र आयुधवतीम् उषितां सर्वशिल्पिभिः सूतमागधसम्बादां श्रीमतीम् अतुलप्रभाम् उच्च अट्टालध्वजवतीं शतग्निशतसङ्कुलां वधूनाटकसङ्गैश्च संयुक्तां सर्वतः पुरीम् उद्यान आम्रवर्णोपेतां महतीं सालमेखलां दुर्गगम्भीरपरिकां दुर्गाम् अन्यैः दुरासदां वाजीवारणसम्पूर्णां गोभिः उष्ट्रैः करैः तथा सामन्तराजसङ्गैश्च बलिकर्मभिः आवृतां नानादेशनिवासैश्च वणिग्भिः उपशोभितां प्रसादैः रत्नविकृतैः पर्वतैः इव शोभितां कूटागारैश्च सम्पूर्णाम् इन्द्रस्य इव अमरावतीं चित्राम् अष्टापद आकारां वरनारीगणायुतां सर्वरत्नसमाकीर्णां विमानगृहशोभितां गृहगाढाम् अविच्छिद्रां समभूमौ निवेशितां शालीतण्डुलसम्पूर्णाम् इक्षुकाण्डरसोदकां दुन्दुभिः मृदङ्गैश्च वीणाभिः पणवैस्तथा नादितामृशम् अत्यर्थं पृथिव्यां ताम् अनुत्तमां विमानम् इव सिद्धानां तपसा अधिगतं दिवि सुनिवेशितवेश्मान्तां नरोत्तमसमावृतां ये च बाणैः न विद्यन्ति विविक्तम् अपरापरं शब्दवेद्यं च विततं लघुहस्ता विशारदाः सिंहव्याघ्रवराहाणां मत्तानां नदतां वने हन्तारः निशितैः शस्त्रैः बलात् बाहुबलैरपि तादृशानां सहस्रैः ताम् अभिपूर्णां महारथैः पुरीम् आवासयामास राजा दशरथः तदा ताम् अग्निमद्भिः गुणवद्भिः आवृतां द्विजोतमैः षडङ्गपारगैः सहस्रदैः सत्यरथैः महात्मभिः महर्षिकल्पैः ऋषिभिश्च केवलैः इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे पञ्चमः सर्गः। सीतारामाभ्यां नमः। षष्ठः सर्गः। तस्यां पुर्याम् अयोध्यायां दिवेदवित् सर्वसङ्ग्रहः दीर्घदर्शी महातेजाः पौरजानपदप्रियः इक्ष्वाकूणामतिरथः यज्वा धर्मपरो वशी महर्षिकल्पः राजर्षिः त्रिषु लोकेषु विश्रुतः बलवान् निहत अमित्रः पवित्रवान् विजित इन्द्रियः धनैश्च संचयैः च अन्यैः शक्रवैश्रवण उपमः यथा मनुः महातेजा लोकस्य परिरक्षिता तथा दशरथः राजा लोकस्य परिरक्षिता तेन सत्याभिसन्धेन त्रिवर्गम् अनुतिष्ठिता पालिता सा पुरी श्रेष्ठा इन्द्रेण एव अमरावती तस्मिन् पुरवरे हृष्टा धर्मात्मना मानः बहुश्रुताः नराः तुष्टा धनैः स्वैः अलुब्धाः सत्यवादिनः न अल्पसंनिचयः कश्चिद् आसीत् तस्मिन् पुरोत्तमे कुटुम्बीयो हि असिद्धार्थः अगव अश्वधनधान्यवान् कामीवान् कदर्यः वा नृशंसः पुरुषः क्वचित् द्रष्टुं शक्यम् अयोध्यायां न अविद्वान् न च नास्तिकः सर्वे नराश्च नार्यश्च धर्मशीलाः सुसंयताः मुदिताः शीलवृत्ताभ्यां महर्षयः इव अमलाः न अकुण्डली न अमुकुटी न अस्रग्वी न अल्पभोगवान् न अमृष्टः न लिप्तांगः न असुगन्धश्च विद्यते न अमृष्टभोजी न अदाता न अपि अनङ्गद निष्कदृक् न अकस्थाभरणः वापि दृश्यते न अपि अनात्मवान् न अनाहित अग्निः न
अयज्वा न क्षुद्रः वा न तस्करः कश्चिद् आसीत् अयोध्यायां न च आवृत्तः न शङ्करः स्वकर्मनिरताः नित्यं ब्राह्मणाः विजित इन्द्रियाः दान अध्ययनशीलाश्च संयताश्च प्रतिग्रहे नास्तिकः न अनृति वापि न कश्चित् बहुश्रुतः न असूयकः न च अशक्तः न अविद्वान् विद्यते क्वचित् न अषडङ्गविद् अत्र अस्ति न अव्रतः न असहस्रदः न दीनः चित्तचित्तः वा व्यतितः वापि कश्चन कश्चित् नरो वा नारी वा न अश्रीमान् नापि अरूपवान् द्रष्टुं शक्यम् अयोध्यायां नापि राजनी अभक्तिमान् वर्णेषु अग्रयचतुर्थेषु देवतातिथिपूजकाः कृतज्ञाश्च वदान्याश्च शूराः विक्रमसंयुताः दीर्घायुषः नराः सर्वे धर्मं सत्यं च संहिताः पुत्रपौत्रैश्च नित्यं स्त्रीभिः पुरोत्तमे क्षत्रं बहुमुखं च आसीद् वैश्याः क्षत्रमनुव्रताः शूद्राः स्वकर्मनिरताः त्रीन् वर्णान् उपचारिणः सा तेन इक्ष्वाकुनाथेन पुरी सुपरिरक्षिता यथा पुरस्तात् मनुना मानवेन्द्रेण धीमता योधानाम् अग्निकल्पानां पेशलानाम् अमर्षिणां सम्पूर्णा कृतविद्यानां गुहाकेसरिणाम् इव काम्बोजविषये जातैः बाह्लीहैश्च हयोत्तमैः वनायुजैः नदीजैश्च पूर्णा हरिहयोत्तमैः विन्ध्यपर्वतजैः मत्तैः पूर्णा हेमवतैरपि मदान्वितैः अतिबलैः मातङ्गैः पर्वतोपमैः ऐरावतकुलीनैश्च महापद्मकुलैः तथा अञ्जनादपि निष्क्रान्तैः वामनादपि च द्विपैः भद्रैः मन्द्रैः मृगैश्चैव भद्रमन्द्रमृगैः तथा भद्रमृगैः मृगमन्द्रैश्च सापुरी नित्यमत्तैः सदा पूर्णाः नागरैः अचलसन्निभैः सायोजने द्वे च भूयः सत्यनामां प्रकाशते यस्यां दाशरथः राजा वसन् जगत् अपालयत् तां पुरीं स महातेजा राजा दशरथो महान् शशाश शमित अमित्रः नक्षत्राणीव चन्द्रमाः तां सत्यनामां दृढतोरण अर्गलां गृहैः विचित्रैः उपशोभितां विशिवां पुरीमयोध्यां नृसहस्रसङ्कुलां शशास वै शक्रसमो महीपतिः इतिहासे श्रीमद्वाल्मीकि रामायणे आदिकाव्ये बालकाण्डे षष्ठः सर्गः सीतारामाभ्यां नमः। सप्तमः सर्गः तस्य अमात्याः गुणैः आसन् इक्ष्वाकोः सुमहात्मनः मन्त्रज्ञाश्च इङ्गितज्ञाश्च नित्यं प्रियहिते रताः अष्टौ बभूवुः वीरस्य तस्य अमात्याः यशस्विनः शुचयः च अनुरक्ताश्च राजकृत्येषु नित्यशः दृष्टिः जयन्तः विजयः सुराष्ट्रः राष्ट्रवर्धनः अकोपः धर्मपालश्च सुमन्त्रश्च अष्टमो अर्थवित् ऋत्विजौ द्वौ अभिमतौ तस्याः तां ऋषिसत्तमौ वसिष्ठः वामदेवश्च मन्त्रिणश्च तथा अपरे सुयज्ञो अपि अथ जाबालिः काश्यपो अपि अथ गौतमः मार्कण्डेयस्तु दीर्घायुः तथा कात्यायनः द्विजः एतैः ब्रह्मर्षिभिः नित्यं ऋत्विजस्तस्य पौर्वकाः विद्याविनीताः श्रीमन्तः कुशलाः नियत इन्द्रियाः श्रीमन्तश्च महात्मानः शत्रज्ञाः दृढविक्रमाः कीर्तिमन्तः प्रणिहिताः यथा वचनकारिणः तेजश्मायशप्राप्ताः स्मितपूर्वाभिभाषिणः क्रोधात् कामार्थहेतोः वा न ब्रूयुः अनृतं वचः तेषाम् अविदितं किञ्चित् स्वेषु नास्ति परेषु वा क्रियमाणं कृतं वापि चारेण
अपि चिकीर्षितं कुशलव्यवहारेषु सौहृदेषु परिचिताः प्राप्तकालं यथा दण्डं धारयेयुः सुतेषु अपि कोशसङ्ग्रहेण युक्ता बलस्य च परिग्रहे अहितं चापि पुरुषं न हिंस्युः अविदूषकं वीराश्च नियत उत्साहाः राजशास्त्रम् अनुष्ठिताः शुचीनां रक्षितारश्च नित्यं विषयवासिनां ब्रह्मचत्रम् अहिंसन्तः ते कोशं समपूरयन् सुतीक्ष्णदण्डाः सम्प्रेक्ष्य पुरुषस्य बलाबलं शुचीनाम् एकबुद्धीनां सर्वेषां सम्प्रजानतां न आसीत् पुरे वा राष्ट्रे वा मृषावादी नरः क्वचित् न दुष्टः तत्र आसीत् परदार रतिः नरः प्रशान्तं सर्वम् एव आसीत् राष्ट्रं पुरवरं च तत् सुवाससः सुवेशाश्च ते च सर्वे शुचिव्रताः हितार्थाश्च नरेन्द्रस्य जागृतः नयचक्षुषा गुरोः गुणगृहीताश्च प्रख्याताश्च पराक्रमैः विदेशु अपि विज्ञाताः सर्वतो बुद्धिनिश्चयाः अवितः गुणवन्तश्च न च आसन् गुणवर्जिताः सन्धिविग्रहतत्त्वज्ञाः प्रकृत्या सम्पदा अन्विताः मन्त्रसंवरणे शक्ताः सूक्ष्मासु बुद्धिषु नीतिशास्त्रविशेषज्ञाः सततं प्रियवादिनः ईदृशैः तैः अमात्यैश्च राजा दशरथो अनघः उपपन्नः गुण उपेतैः अन्वशासत् वसुन्धराम् अवेक्ष्यमाणश्चारेण प्रजाधर्मेण रक्षयन् प्रजानां पालनं कुर्वन् अधर्मं परिवर्जयन् विश्रुतः त्रिषु लोकेषु वदान्यः सत्यसङ्गरः स तत्र पुरुषव्याघ्रः शशास पृथिवीम् इमां न अद्य गच्छत् विशिष्टं वा तुल्यं वा शत्रुमात्मनः मित्रवान् नत सामन्तः प्रतापहतकण्टकः स शशास जगत्राजा दिवि देवपतिः यथा तैः मन्त्रिभिः मन्त्रहितैः निविष्टैः वृतः अनुरक्तैः कुशलैः समर्थैः स पार्थिवः दीप्तिम् अवापयुक्तः तेजोमयैः गोभिः इव उदितः अर्कः। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे सप्तमः सर्गः। सीतारामाभ्यां नमः। अष्टमः सर्गः। तस्य च एवं प्रभावस्य धर्मज्ञस्य महात्मनः सुत अर्थं तप्यमानस्य न आसीत् वशङ्करः सुतः चिन्तयानस्य तस्य एवं बुद्धिः आसीत् महात्मनः सुतार्थं वाजिमेदेन किमर्थं न यजामि अहं स निश्चितां मतिं कृत्वा यष्टव्यम् इति बुद्धिमान् मन्त्रिभिः सह धर्मात्मा सर्वैः अपि कृतात्मभिः ततो अब्रवीत् महातेजाः सुमन्त्रं मन्त्रिसत्तमं शीघ्रमानय मे सर्वान् गुरून् तान् पुरोहितान् ततः सुमन्त्रः त्वरितं गत्वा त्वरितविक्रमः समानयन् स तान् सर्वान् समस्तान् वेदपारगान् सुयज्ञं वामदेवं च जाबालिं मतकाश्यपं पुरोहितं वसिष्ठं च ये च अपि अन्ये द्विजोत्तमाः तान् पूजयित्वा धर्मात्मा राजा दशरथः तदा इदं धर्मार्थसहितं श्लक्ष्णं वचनमब्रवीत् मम लालप्यमानस्य सुतार्थं नास्ति वै सुखं तदर्थं हयमेदेन यच्छामि इति मतिर्मम तदहं यष्टुमिच्छामि शास्त्रदृष्टेन कर्मणा कथं प्राप्स्यामि अहं कामं बुद्धिः अत्र विचिन्त्यतां ततः साधु इति तद्वाक्यं ब्राह्मणाः प्रत्यपूजयन् वसिष्ठप्रमुखाः सर्वे पार्थिवस्य मुखे ईरितम् ऊचुश्च परमप्रीताः सर्वे दशरथं वचः संवाराः सम्प्रियन्तां ते तुरगश्च विमुच्यताम् सरयुवाश्च उत्तरे तीरे यज्ञभूमिः विधीयतां सर्वदा प्राप्स्यसे पुत्रान् अभिप्रेतांश्च पार्थिव यस्य ते धार्मिकी बुद्धिः इयं पुत्रार्थमागता ततः तुष्टः अभवत् राजा श्रुत्वा एतद्विजभाषितम् अमात्यान् अब्रवीत् राजा हर्षव्याकुललोचनः संवाराः सम्प्रियन्तां मे गुरूणां वचनातिः समर्थ अधिष्ठितश्च अश्वः स उपाध्यायः विमुच्यतां सरयुवाश्च उत्तरे तीरे यज्ञभूमिः विधीयतां शान्तयः चापि वर्धन्तां
यदा कल्पं यथाविधि शक्यः प्राप्तुम् अयं यज्ञः सर्वेण अपि महीक्षिता न अपराधो भवेत् कष्टः यदि अस्मिन् क्रतुसप्तमे छिद्रं हि मृगयन्ते स्म विद्वांसः ब्रह्मराक्षसाः विधिहीनस्य यज्ञस्य सद्यः कर्ता विनश्यति तद्यथा विधिपूर्वं मे क्रतुः एष समाप्यते तथा विधानं क्रियतां समर्थाः साधनेषु इति तथा इति च अब्रुवन् सर्वे मन्त्रिणः प्रतिपूजिताः पार्थिवेन्द्रस्य तद्वाक्यं यथा पूर्वं निशम्यते तथा द्विजाः ते धर्मज्ञाः वर्धयन्तः नृपोत्तमम् अनुज्ञातः ततः सर्वे पुनः जग्मुः यथागतं विसर्जयित्वा तान् विप्रान् सचिवान् इदम् अब्रवीत् ऋत्विग्भिः उपसन्दिष्टः यथावत् क्रतुः आप्यथाम् इत्युक्त्वा नृपशार्दूलः सचिवान् उपस्थितान् विसर्जयित्वा सोम्भेष्म प्रविवेश महामतिः ततः स गत्वा ताः पत्नीः नरेन्द्रः हृदयङ्गमाः उवाच दीक्षां विशत यच्छे अहं सुत कारणात् तासां तेन अतिकान्तेन वचनेन सुवर्चसां मुखपद्मानि अशोभन्त पद्मानीव हिमात्यये इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 8मः सर्गः सीतारामाभ्यां नमः। 9मः सर्गः एतच्छ्रुत्वा रघः सूतः राजानमिदमब्रवीत् श्रूयतां तत्पुरावृत्तं पुराणे च मया श्रुतं ऋत्विग्भिः उपदिष्टो अयं पुरावृत्तः मया श्रुतः सनत्कुमारः भगवान् पूर्वं कथितवान् कथां ऋषीणां सन्निधौ राजन् तव पुत्र आगमं प्रति काश्यपस्य च पुत्रो अस्ति विभाण्डक इति श्रुतः ऋष्यशृङ्ग इति ख्यातः तस्य पुत्रः भविष्यति स वने नित्यसंवृद्धः मुनिः वनचरः सदा न अन्यं जानाति विप्रेन्द्रः नित्यं पित्र अनुवर्तनात् द्वैविध्यं ब्रह्मचर्यस्य भविष्यति महात्मनः लोकेषु प्रतितं राजन् विप्रैश्च कथितं सदा तस्य एवं वर्तमानस्य कालः समभिवर्तत अग्निं शुश्रूषमाणस्य पितरं च यशस्विनम् एतस्मिन्नेव काले तु रोमपादः प्रतापवान् अङ्गेषु प्रतितः राजा भविष्यति महाबलः तस्य व्यतिक्रमात् राज्ञः भविष्यति सुदारुणा अनावृष्टिः सुघोरा वै सर्वलोकभयावहा अनावृष्ट्यां तु वृत्तायां राजा दुःखसमन्वितः ब्राह्मणान् श्रुतसमृद्धान् समानीय प्रवक्ष्यति भवन्तः श्रुतकर्माणः लोकचरित्रवेदिनः समादिशन्तो नियमं प्रायश्चित्तं यदा भवेत् इत्युक्ताः ते ततो राज्ञा सर्वे ब्राह्मणसत्तमाः वक्ष्यन्ति ते महीपालं ब्राह्मणा वेदपारगाः विभाण्डकसुतं राजन् सर्व उपायैः आनाय हि महीतु महीपाल ऋषेशृङ्गं सुसत्कृतं विभाण्डकसुतं राजन् ब्राह्मणं वेदपारगं प्रयच्छ कन्यां शान्तां वै विधिना सुसमाहितः तेषां तु वचनं श्रुत्वा राजा चिन्तां प्रपश्यते केन उपायेन वै शक्यम् इह आनेतुं स वीर्यवान् ततो राजा विनिश्चित्य सः मन्त्रिभिः आत्मवान् पुरोहितम् अमात्यांश्च प्रेषयिष्यति सत्कृता ते तु राज्ञः वचः श्रुत्वा व्यथिता विनत आननाः न गच्छेम ऋषेः भीताः अनुनेष्यन्ति तं नृपं वक्ष्यन्ति चिन्तयित्वा ते तस्य उपायांश्च तान् क्षमान् आनेष्यामः वयं विप्रं न च दोषो भविष्यति एवम् अङ्ग अधिपैः न एव गणिकाभिः ऋषेः सुतः आनीतो अवश्यद्देवः शान्ता च अस्मै प्रदीयते ऋषेशृङ्गस्तु जामाता पुत्रान् तव विधास्यति सनत्कुमार कथितं एतावद् व्याकृतं मया अतः हृष्टः दशरथः सुमन्त्रं प्रत्यभाषत यथा ऋष्यशृङ्गः तु आनीतः येन उपायेन शोच्यताम् इत्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 9मः सर्गः श्री सीतारामाभ्यां नमः। 10मः सर्गः
सुमन्त्रश्चोदितो राज्ञा प्रोवाच इदं वचः तदा यथा ऋष्यशृङ्गस्तु आनीतः येन उपायेन मन्त्रिभिः तन्मे निगदितं सर्वं शृणु मे मन्त्रिभिः सह रोमपादम् उवाच इदं सः अमात्यः पुरोहितः उपायो निरपायः अयम् अस्माभिः अभिचिन्तितः ऋष्यशृङ्गः वनचरः तपस्वाध्याय संयुतः अनभिज्ञस्तो नारीणां विषयाणां सुखस्य च इन्द्रियार्थैः अभिमतैः नरचित्तप्रमादिभिः पुरम् आनयिष्यामः क्षिप्रं च अद्यवसीयताम् गणिकाः तत्र गच्छन्तु रूपवत्यः सुअलङ्कृताः प्रलोभ्य विविध उपायैः आनेशन्ति इह सत्कृताः श्रुत्वा तथा इति राजा च प्रत्युवाच पुरोहितो मन्त्रिणश्च तदा चक्रुश्च ते तथा वारमुख्यास्तु तच्छ्रुत्वा वनं प्रविशुः महत् आश्रमस्य विदूरे अस्मिन् यत्नं कुर्वन्ति दर्शने ऋषेः पुत्रस्य धीरस्य नित्यम् आश्रमवासिनः पितुः स नित्यसन्तुष्टः न अतिचक्राम च आश्रमात् न तेन जन्म प्रभृति दृष्टपूर्वं तपस्विना स्त्री वा पुमान् वा यच्च अन्यत् सत्वं नगरराष्ट्रजं ततः कदाचित् तं देशम् आजगाम यदृच्छया विभाण्डकसुतः तत्र ताश्च अपश्यत् वराङ्गनाः ताः चित्रवेषाः प्रमदा गायन्त्यः मधुरस्वरं ऋषिपुत्रम् उपागम्य सर्वावचनम् अब्रुवन् कस्त्वं किं वर्तसे ब्रह्मन् ज्ञातुमिच्छामहे वयम् एकः त्वं विजने दूरे वने चरसि शंसनः अदृष्टरूपास्ताः तेन काम्यरूपा वने स्त्रियः हार्दात् तस्य मतिः जाता आख्यातुं पितरं सुखं पिता विभाण्डको अस्माकं तस्य अहं सुत औरसः ऋष्यशृङ्ग इति ख्यातं नाम कर्म च मे भुवि इह आश्रमपदो अस्माकं समीपे शुभदर्शनाः करिष्ये वो अत्र पूजां वै सर्वेषां विधिपूर्वकं ऋषिपुत्रवचः श्रुत्वा सर्वासां मतिः आसवै तदा आश्रमपदं द्रष्टुं जग्मुः सर्वाः ततो अङ्गनाः गतानां तु ततः पूजां ऋषिः पुत्रश्चकारः इदम् अर्घ्यम् इदं पाद्यम् इदं मूलं फलं च नः प्रतिगृह्यतु तां पूजां सर्वाः एव सम् उत्सुकाः ऋषेः भीताश्च शीघ्रं तु गमनाय मतिं ददुः अस्माकम् अपि मुख्यानि फलानि इमानि हे द्विज गृहाण विप्र भद्रं ते भक्षयस्व माचिरं ततः ताः तं समालिङ्ग्य सर्वाः हर्षसमन्विताः मोदकान् प्रददुः तस्मै भक्षयांश्च विविधान् शुभान् तानि च आस्वाद्य तेजस्वी फलानि इति स्म मन्यते अनास्वादितपूर्वाणि वने नित्यनिवासिना आपृच्य च तदा विप्रं व्रतचर्यां निवेद्य च गच्छन्ति स्म अपदेशात् ताः भीताः तस्य पितुः स्त्रियः गतासु तासु सर्वासु काश्यपस्य आत्मजः द्विजः अस्वस्थहृदयश्च आसीत् दुःखाच्च परिवर्तते ततो अपरे द्युः तं देशमाजगाम स वीर्यवान् विभाण्डकसुतः श्रीमान् मन सञ्चिन्तयन् मुहुः मनोज्ञा यत्र ता दृष्टाः वारमुख्याः सुअलङ्कृताः दृष्ट्वा एव च ततो विप्रम् आयान्तं हृष्टमानसाः उपसृत्य ततः सर्वाः ताः तम् ऊचुः इदं वचः ये हि आश्रमपदं सौम्य अस्माकम् इति च अब्रुवन् चित्राणि अत्र बहूनि स्युः मूलानि च फलानि च तत्रापि एष विशेषेण विधिः भविता ध्रुवम् श्रुत्वा तु वचनं तासां सर्वासां हृदयङ्गमं गमनाय मतिं चक्रे तं च निन्युः तथा स्त्रियः तत्र च आनीयमाने तु विप्रे तस्मिन् महात्मनि ववर्ष सहसा देवः जगत्प्रह्लादयंस्तदा वर्षेण एव आगतं विप्रं तापसं च नराधिपः प्रत्युद्गम्य मुनिं प्रह्वः शिरसा च महीं गतः अर्घ्यं च प्रददौ तस्मै न्यायतः सुसमाहितः वव्रे प्रसादं विप्रेन्द्रान् मा विप्रं मन्युः आविशेत् अन्तःपुरं प्रवेश्य अस्मै कन्यां दत्त्वा यदा विधि शान्तां शान्तेन मनसा राजा हर्षम् अवापसः एवं स न्यवसत् तत्र सर्वकामैः सुपूजितः ऋष्यशृङ्गः महातेजाः शान्तया सह भार्यया इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 10 सर्गः सीतारामाभ्यां नमः।